श्रीगणेशमङ्गलाष्टकम्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चेन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम्। सुमुखाय सुषुण्डाग्रोक्षिप्तामृतघटाय च सुरवृन्दनिसेव्याय चेष्टदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्धविलसन्मस्तकाय च चरणावनतानर्थतारणायास्तु मङ्गलम्। वक्रतुण्डाय वटवे वन्याय वरदाय च निरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनाथाय मङ्गलं हरसूनने मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। श्रीगणेशमङ्गलाष्टकं सम्पूर्णम्। हरिद्रागणेशकवचं श्रीगणेशाय नमः। ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये। पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि। सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः। गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा। विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम। विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके। गजवक्त्रः कटिदेशे एकदन्तो नितम्बके। लम्बोदरः सदा पातु गुह्यदेशे ममारुणः। व्यालयज्ञोपवीते मां पातु पादयुगे सदा। जापकः सर्वदा पातु जानुजङ्घे गणाधिपः। हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः। य इदं प्रपठेन्नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं। सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं। सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं। सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं। ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः। पठनाद्धारणादेव नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं। समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हारिद्रस्य महादेवी विघ्नराजस्य भूतले। किमन्यैरसदालापैर्यत्रायुर्व्ययतामियात्। विश्वसारतन्त्रे हरिद्रागणेशकवचं सम्पूर्णम्। एकाक्षरगणपतिकवचं श्रीगणेशाय नमः। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने। कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वती उवाच भगवन् देवदेवेश लोकानुग्रहकारकः। इदानीं श्रोत्रिमिच्छामि कवचं यत्प्रकाशितम्। एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा।
वदैतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणुदेवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदं। यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति हि। त्रिकालमेककालं वा ये पठन्ति सदा नराः। तेषां क्वापि भयं नास्ति सङ्ग्रामे सङ्कटे गिरौ। भूतवेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेद्गणनायकं। न च सिद्धिमाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः। तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाज्ञेयं यस्य कस्यचित्। तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः। त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता। गं बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये। सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानम् रक्ताम्भोजस्वरूपं लसदरुणसरोजाधिरूढं त्रिनेत्रं। पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं। शक्त्या युक्तं गजास्यं प्रथुतरजठरं नागयज्ञोपवीतं। देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। गणेशो मे शिरः पातु भालं पातु गजाननः। नेत्रे गणपतिः पातु गजकर्णः श्रुति मम। कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः। मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः। जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः। वाचं विनायकः पातु कष्टं पातु महोत्कटः। स्कन्धौ पातु गजस्कन्धो बाहू मे विघ्ननाशनः। हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः। हृदयं मे गणपतिरुदरं मे महोदरः। नाभिगम्भीरहृदयः पृष्ठं पातु सुरप्रियः। कटिं मे विकटः पातु गुह्यं मे गुहपूजितः। ऊरु मे पातु कौमारं जानुनी च गणाधिपः। जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः। चरणौ दुर्जयः पातुर्साङ्गं गणनायकः। आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः। दक्षिणे पातु सिद्धिसो वामे विघ्नधरार्चितः। प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः। आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमाशुतः। नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः। प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः। कौबेर्यां सर्वसिद्धिसः ईशान्यामीशनन्दनः। ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः। दिवागोच्छीरधवलः पातु नित्यं गजाननः। रात्रौ पातु गणक्रीडः सन्ध्योऽसुरवन्दितः। पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा। ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः। सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां। धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः। धनं धान्यं गृहं दारान् पौत्रान् सखींस्तथा। एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः। सिद्धिदं कीर्तितं देवी प्रपठेन्नियतः शुचिः। एककालं द्विकालं वापि भक्तिमान्। न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते। सर्वपापविनिर्मुक्तो जायते भुवि मानवः। यं यं कामयते नित्यं सुदुर्लभमनोरथं। तं तं प्राप्नोति सकलं क्षणमाशान्नात्र संशयः।
मोहनस्तम्भनाकर्षमारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमम् न वाच्यते स विघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवद्धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिकरे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च दातव्यं भक्तियुक्ताय गुरुदेवपराय च। श्रीरुद्रयामले एकाक्षर गणपति कवचम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव। श्री गणेश मंगलाष्टकम। गजाननाय गांगेय सहजाय सदात्मने गौरी प्रियतनुजाय गणेशायास्तु मंगलम नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मंगलम् इभवक्त्राय चेन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मंगलम् सुमुखाय सुषुण्डाग्रोक्षिप्तामृतघटाय च सुरवृन्दनिसेव्याय चेष्टदायास्तु मंगलम् चतुर्भुजाय चन्द्रार्धविलसन्मस्तकाय च चरणावनतानर्थतारणायास्तु मंगलम् वक्रतुण्डाय वटवे वन्याय वरदाय च निरूपाक्षसुतायास्तु विघ्ननाशाय मंगलम् प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मंगलम् मंगलं गणनाथाय मंगलं हरसूनने मंगलं विघ्नराजाय विघ्नहर्तेस्तु मंगलम् श्लोकाष्टकमिदं पुण्यं मंगलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। श्रीगणेशमङ्गलाष्टकं सम्पूर्णम्। हरिद्रागणेशकवचं श्रीगणेशाय नमः। ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः व्यालयज्ञोपवीते मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठेन्नित्यं गणेशस्य महेश्वरी
कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैरसदालापैर्यत्रायुर्व्ययतामियात् विश्वसारतन्त्रे हरिद्रागणेशकवचं सम्पूर्णम् एकाक्षरगणपतिकवचं श्रीगणेशाय नमः। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वती उवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रिमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणुदेवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदं यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति हि त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतबेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेद्गणनायकं न च सिद्धिमाप्नोति मूढो वर्षशतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयं प्रयत्नेन नाज्ञेयं यस्य कस्यचित् तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता गं बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानं रक्ताम्भोजस्वरूपं लसदरुणसरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं शक्त्या युक्तं गजास्यं प्रथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धौ पातु गजस्कन्धो बाहू मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिरुदरं मे महोदरः नाभिगम्भीरहृदयः पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मेऽग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धिसो वामे विघ्नधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमाशुतः
नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः। प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः। कौबेर्यां सर्वसिद्धिसः ईशान्यामीशनन्दनः। ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः। दिवागोच्छीरधवलः पातु नित्यं गजाननः। रात्रौ पातु गणक्रीडः सन्ध्योऽसुरवन्दितः। पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा। ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः। सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां। धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः। धनं धान्यं गृहं दारान् पौत्रान् सखींस्तथा। एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः। सिद्धिदं कीर्तितं देवी प्रपठेन्नियतः शुचिः। एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते। सर्वपापविनिर्मुक्तो जायते भुवि मानवः। यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षण्मासान्नात्र संशयः। मोहनस्तम्भनाकर्षमारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा। सर्वविघ्नहरं देवं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं। धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमम्। न वाच्यते स विघ्नौघैः कदाचिदपि कुत्रचित्। भूर्जे लिखित्वा विधिवद्धारयेद्यो नरः शुचिः। एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम्। एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं। यो धारयेन्महेशानि न विघ्नैरभिभूयते। गणेशहृदयं नाम कवचं सर्वसिद्धिदं। पठेद्वा पाठयेद्वापि तस्य सिद्धिकरे स्थिता। न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित्। दातव्यं भक्तियुक्ताय गुरुदेवपराय च। दातव्यं भक्तियुक्ताय गुरुदेवपराय च। श्रीरुद्रयामले एकाक्षरगणपतिकवचं संपूर्णम्। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव। श्री गणेश मंगलाष्टकम्। गजाननाय गांगेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चेन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम्। सुमुखाय सुषुण्डाग्रोक्षिप्तामृतघटाय च सुरवृन्दनिसेव्याय चेष्टदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्धविलसन्मस्तकाय च चरणावनतानर्थतारणायास्तु मङ्गलम्। वक्रतुण्डाय वटवे वन्याय वरदाय च निरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनाथाय मङ्गलं हरसूनने मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। श्रीगणेशमङ्गलाष्टकं सम्पूर्णम्। हरिद्रागणेशकवचं श्रीगणेशाय नमः। ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये।
पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि। सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः। गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा। विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम। विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके। गजवक्त्रः कटिदेशे एकदन्तो नितम्बके। लम्बोदरः सदा पातु गुह्यदेशे ममारुणः। व्यालयज्ञोपवीते मां पातु पादयुगे सदा। जापकः सर्वदा पातु जानुजङ्घे गणाधिपः। हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः। य इदं प्रपठेन्नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं। सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं। सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं। सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं। ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः। पठनाद्धारणादेव नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं। समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हारिद्रस्य महादेवी विघ्नराजस्य भूतले। किमन्यैरसदालापैर्यत्रायुर्व्ययतामियात्। विश्वसारतन्त्रे हरिद्रागणेशकवचं सम्पूर्णम्। एकाक्षरगणपतिकवचं श्रीगणेशाय नमः। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने। कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वती उवाच भगवन् देवदेवेश लोकानुग्रहकारकः। इदानीं श्रोत्रिमिच्छामि कवचं यत्प्रकाशितम्। एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा। वदैतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणुदेवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदं। यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति हि। त्रिकालमेककालं वा ये पठन्ति सदा नराः। तेषां क्वापि भयं नास्ति सङ्ग्रामे सङ्कटे गिरौ। भूतवेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेद्गणनायकं। न च सिद्धिमाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः। तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाज्ञेयं यस्य कस्यचित्। तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः। त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता। गं बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये। सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानं रक्ताम्भोजस्वरूपं लसदरुणसरोजाधिरूढं त्रिनेत्रं। पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं। शक्त्या युक्तं गजास्यं प्रथुतरजठरं नागयज्ञोपवीतं। देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। गणेशो मे शिरः पातु भालं पातु गजाननः। नेत्रे गणपतिः पातु गजकर्णः श्रुति मम।
कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः। मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः। जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः। वाचं विनायकः पातु कष्टं पातु महोत्कटः। स्कन्धौ पातु गजस्कन्धो बाहू मे विघ्ननाशनः। हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः। हृदयं मे गणपतिरुदरं मे महोदरः। नाभिगम्भीरहृदयः पृष्ठं पातु सुरप्रियः। कटिं मे विकटः पातु गुह्यं मे गुहपूजितः। ऊरु मे पातु कौमारं जानुनी च गणाधिपः। जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः। चरणौ दुर्जयः पातुर्साङ्गं गणनायकः। आमोदो मेऽग्रतः पातु प्रमोदः पातु पृष्ठतः। दक्षिणे पातु सिद्धिसो वामे विघ्नधरार्चितः। प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः। आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमाशुतः। नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः। प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः। कौबेर्यां सर्वसिद्धिसः ईशान्यामीशनन्दनः। ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः। दिवागोच्छीरधवलः पातु नित्यं गजाननः। रात्रौ पातु गणक्रीडः सन्ध्योऽसुरवन्दितः। पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा। ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः। सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां। धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः। धनं धान्यं गृहं दारान् पौत्रान् सखींस्तथा। एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः। सिद्धिदं कीर्तितं देवी प्रपठेन्नियतः शुचिः। एककालं द्विकालं वापि भक्तिमान्। न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते। सर्वपापविनिर्मुक्तो जायते भुवि मानवः। यं यं कामयते नित्यं सुदुर्लभमनोरथं। तं तं प्राप्नोति सकलं क्षणमाशान्नात्र संशयः। मोहनस्तम्भनाकर्षमारणोच्चाटनं वशं। स्मरणादेव जायन्ते नात्र कार्या विचारणा। सर्वविघ्नहरं देवं ग्रहपीडानिवारणं। सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं। धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमम्। न वाच्यते स विघ्नौघैः कदाचिदपि कुत्रचित्। भूर्जे लिखित्वा विधिवद्धारयेद्यो नरः शुचिः। एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम्। एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम्। यो धारयेन्महेशानि न विघ्नैरभिभूयते। गणेशहृदयं नाम कवचं सर्वसिद्धिदं। पठेद्वा पाठयेद्वापि तस्य सिद्धिकरे स्थिता। न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित्। दातव्यं भक्तियुक्ताय गुरुदेवपराय च। दातव्यं भक्तियुक्ताय गुरुदेवपराय च। श्रीरुद्रयामले एकाक्षर गणपति कवचम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव।